नमस्कार दोस्तों, संस्कृत समाधान चैनल में आपका स्वागत है। मैं सुरेंद्र खेड़ा एक बार फिर आपके सामने उपस्थित हूँ। ईश्वर कृष्ण प्रणीता सांख्य कारिका का मूल वाचन लेकर पाठ शुरू करते हैं। सांख्य कारिका। दुःखत्रय अभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सपार्था चैन्न एकान्ता अत्यन्ततो अभावात् दृष्टवदानुश्रविका साह्य विशुद्धिक्षय अतिशययुक्तः तदविप्रीतः श्रेयान् व्यक्तव्यक्तज्ञ विज्ञानात् मूल प्रकृतिरविकृतिः महादाद्या प्रकृतिविकृतया सप्त षोडशकस्तु विकारो न प्रकृतिर्न विकृति पुरुषः। दृष्ट अनुमान आप्तवचनञ्च सर्वप्रमाण सिद्धत्वात् त्रिविधं प्रमाणम् इष्टिं प्रमेय सिद्धि प्रमाणाद्धिः प्रतिविषय अध्यवसायो दृष्टं त्रिविधम् अनुमानम् आख्यातम् तल्लिङ्गलिङ्गिपूर्वकम् आप्तश्रुति आप्तवचनन्तु सामान्यतस्तु दृष्टातीन्द्रियाणां प्रतीतिरनुमानात् तस्मादपि च सिद्धं परोक्षम् आप्तगमात् सिद्धम्। अतिदूरात् सामीप्यात् इन्द्रियघातात् मनोनवस्थानात् सौक्ष्म्यात् व्यवधानात् अभिभवात् समानाभिहाराच्च सौक्ष्म्यात् तद् अनुपलब्धिर्नाभावात् कार्यस्तद् उपलब्धेः महदादितच्च कार्यं प्रकृतिस्वरूपं विरूपं च असद्करणाद् उपादान ग्रहणात् सर्वसंभव अभावात् शक्तस्य शक्यकारणात् कारणभावाच्च सत्कार्यम् हेतुमद् अनित्यम् अव्यापी सक्रियम् अनेकम् आश्रितं लिङ्गम् सा अवयव परतन्त्रं व्यक्तं विपरीतम् अव्यक्तम् त्रिगुणविवेकी विषयाः सामान्यचेतनं प्रसवधर्मी व्यक्तं तथा प्रधानं तद्विपरीतस्तथा च पुमान् प्रीत्य प्रीति विषादात्मकाः प्रकाश प्रवृत्ति नियमार्थाः अन्यो अन्या अभिभव आश्रय जनन मिथुन वृत्तयश्च गुणाः सत्त्वं लघु प्रकाशम् इष्टम् उपष्टम्भकं चलं च रजः गुरुवर्णकमेव तमः प्रदीपवच्चा अर्थतो वृत्तिः अविवेक्यादेः सिद्धिस्त्रैगुण्यात् तद्विपर्यय अभावात् कारणगुणात्मकत्वात् कार्यस्य अव्यक्तमपि सिद्धम् भेदानां परिमाणात् समन्वयाशक्तितः प्रवृत्तेश्च कारणकार्यविभागात् अविभागाद् वैश्यरूप्यस्य कारणमस्त्यव्यक्तं प्रवर्तते त्रिगुणतः समुदयाच्च परिणामतः सलिलवत् प्रतिप्रतिगुणाश्रय विशेषात् संघात् परार्थत्वात् त्रिगुणाद्विपर्यय अधिष्ठानात् पुरुषो अस्ति भोक्तृभावात् कैवल्यार्थप्रवृत्तेश्च जनन मरण करणानां प्रतनियमाद् अयुगपत् प्रवृत्तेश्च पुरुष बहुत्वं सिद्धं त्रैगुण विपर्याच्चैव तस्माच्च पर्याय विपर्यास् सिद्धं साक्षित्वमस्य पुरुषस्य कैवल्यं माध्यस्थं दृष्टत्वम् अकर्तृभावश्च
तस्मात् तत्संयोगाद् अचेतनं चेतनावद्विलिङ्गम् गुणकर्तृत्वेऽपि तथा कर्तेव भवत्युदासीनः। पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य पङ्वन्दवध उभयोरपि संयोगस्तत्कृतः सर्गः। प्रकृतेर्महस्ततो अहङ्कारात् तस्मात् गणश्च षोडशकः। तस्मादपि षोडशकात् पञ्चभ्यः पञ्चभूतानि। अध्यवसायो बुद्धि धर्मज्ञानविराग ऐश्वर्यम् सात्विकम् एतद्रूपं तामसमस्ताद् विपर्यस्तम्। अभिमानो अहङ्कारात् तस्मात् द्विविधा प्रवर्तते सर्गः। एकादशकश्च गणस्तन्मात्र पञ्चकश्चैव। सात्विक एकादशकाः प्रवर्तते वैकरात् अहङ्कारात्। भूतादेस्तन्मात्राः सतामसस्तैदसाद् उभयम्। बुद्धीन्द्रियाणि चक्षुः श्रोत्रघ्राणरसनत्वाग्याख्यानि। वाक्पाणिपायूपस्थानि कर्मेन्द्रियाणि आहुः। उभयात्मकम् अत्र मनः संकल्प इन्द्रियं च साधर्म्यात्। गुणपरिणाम विशेषा नानात्वबाह्य भेदाश्च। शब्दादिषु पञ्चानाम् आलोचनं मात इष्यते वृत्तिः। वचनादानि विहरणोत्सर्गानन्दाश्च पञ्चानाम्। स्वलक्षण्यं वृत्तित्रयस्य सैषा भवत्यसामान्या। सामान्यकरणवृत्तिः प्राणाद्यावायवः पञ्च। युगपच्चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टाः। दृष्टे तथापि अदृष्टे त्रस्य तत्पूर्विका वृत्तिः। स्वां स्वां प्रतिपद्यन्ते परस्पर आकूतहेतुकां वृत्तिं। पुरुषार्थ एव हेतुर्न केनचित् कार्यते करणम्। करणं त्रयोदशविधं तद आहरणधारणप्रकाशकरम्। कार्यं च तस्य दशधा आहार्यं धार्यं प्रकाश्यं च। अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यं। साम्प्रतकालं बाह्यं त्रिकालम् अभ्यन्तरं करणम्। बुद्धीन्द्रियाणि तेषां पञ्चविशेषा विशेषविषयाणि। वाग्भवति शब्दविषया शेषाणि तु पञ्चविषयाणि। सान्तःकरणा बुद्धिः सर्वं विषयम् अवगाहते यस्मात्। तस्मात् त्रिविधं करणं द्वारि द्वाराणि शेषाणि। एते प्रदीपकल्पाः परस्परविलक्षणा गुणविशेषाः। कृतस्त्रं पुरुषस्यार्थं प्रकाश्य बुद्धौ प्रयच्छन्ति। सर्वं प्रत्युपभोगं यस्मात् पुरुषस्य साधयति बुद्धिः। सैव चाविषिनष्टि पुनः प्रधानपुरुषान्तरं सूक्ष्मम्। तन्मात्राणि विशेषास्तेभ्यो भूतानि पञ्चभ्यः। एते स्मृतः विशेषाः शान्ता घोराश्च मूढाश्च। सूक्ष्मा माता पितृजाः सह प्रभूतैस्त्रिधा विशेषा स्युः। सूक्ष्मास्तेषां नियता माता पितृजा निवर्तन्ते। पूर्वोत्पन्नम् असक्तं नियतं महदादिसूक्ष्मपर्यन्तं। संसरति निरुपभोगं भावैरधिवासितं लिङ्गम्।
चित्रं यथाशयमृते स्थाणादिभ्यो विना यथा छाया तद्वद्विना विशेषेण तिष्ठति निराश्रयं लिङ्गम् पुरुषार्थहेतुकम् इदं निमित्तं नैमित्तप्रसङ्गेन कृतेर्विभुत्वयोगा नटवद्व्यवतिष्ठते लिङ्गम् सांसिद्धिकाश्च भावाः प्राकृतिका वैकृताश्च धर्माद्याः दृष्टाः करणाश्रयणः कार्याश्रयणश्च कललाद्याः धर्मेण गमन ऊर्ध्वं गमन अधस्ता भवति अधर्मेण ज्ञानेन च अपवर्गो विपर्याद इष्यते बन्धः वैराग्यात् प्रकृतिलयः संसारो भवति राजसाद् रागात् ऐश्वर्याद् अभिघातो विपर्यात् तद्विपर्यासः एष प्रत्ययसर्गो विपर्याशक्ति तुष्टि सिद्ध्याख्याः गुणवैषम्य विमर्दात् तस्य भेदास्तु पंचाशत् पंचविपर्यय भेदा भवन्त्यशक्तिश्च करणवैकल्यात् अष्टाविंशति भेदाः तुष्टिर्नवधाष्टधा सिद्धिः भेदस्तमसो अष्टविधो मोहस्य च दशविधो महामोहाः तामिस्रो अष्टादशधा तथा भवन्त्यन्धतामिस्रः एकादश इन्द्रियवधाः सा बुद्धिवदय शक्तिरुदिष्टाः सप्तदशवदः बुद्धे विपर्यातोष्टि सिद्धीनाम् आध्यात्मिक्यश्चतस्राः प्रकृति उपादान काल भाग्याख्याः बाह्य विषयो परमात् पंचनवतुष्टयो अभिमताः ऊह शब्दो अध्ययनं दुख विघातास्त्रयः सुहृत् प्राप्तिः दानं च सिद्ध्यष्टौ सिद्धे पूर्वोऽङ्कुशस्त्रिविधाः न विना भावलिङ्गेन न विना लिङ्गेन भावनिवृत्ति लिङ्गाख्यो भावाख्यस्तस्मात् द्विविधः प्रवर्तते सर्गाः अष्टविकल्पो दैवस्तैर्यगयोनश्च पंचधा भवति मानसश्चैकविधः समासतो भौतिकः सर्गाः ऊर्ध्वं सत्त्वविशालस्तमो विशालश्च मूलतः सर्गः मध्ये रजो विशालो ब्रह्मादिस्तम्भपर्यन्तः तत्र जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः लिङ्गस्याविनिवृत्तेस्तस्मात् दुःखं स्वभावेन इत्येष प्रकृतिकृतो महदादिविशेषभूतपर्यन्तः प्रतिपुरुषविमोक्षार्थं स्वार्थ इव परार्थ आरम्भः वत्सविवृद्धिनिमित्तं क्षीरस्य यथा प्रवृत्तिरज्ञस्य पुरुषविमोक्षं निमित्तं तथा प्रवृत्तिप्रधानस्य औत्सुक्यनिवृत्त्यर्थं यथा क्रियासु प्रवर्तते लोकः पुरुषस्य विमोक्षार्थं प्रवर्तते तद्वद्व्यक्तम् अदङ्गस्य दर्शयित्वा निवर्तते नर्तकी यथा नृत्यात् पुरुषस्य तथा आत्मानं प्रकाश्य विनिवर्तते प्रकृतिः नानाविधिरूपायैः रूपकारिण्य अनुपकारिणः पुंसः गुणवत्यगुणस्य तस्या अर्थम् अपार्थकं चरतिः प्रकृतेः सुकुमारतरं न किञ्चित् अस्तीति मे मतिर्भवति या दृष्टास्मीति पुनर्न दर्शनमुपैति पुरुषस्य
तस्मान्न बध्यते अद्धा न मुच्यते नापि संसरति कश्चित् संसरति बध्यते मुच्यते च नानाशया प्रकृतिः रूपै सप्तभिरेव तु बध्नात्या आत्मानम् आत्मना प्रकृतिः सैव च पुरुषार्थं प्रति विमोचयत्येकरूपेण एवं तत्त्वाभ्यासान् नास्मि नामेनाहम् इत्यपरिशेषम् अविपर्याद् विशुद्धं केवलम् उत्पद्यते ज्ञानम् तेन निवृत्तप्रसवाम् अर्थवशात् सप्तरूपविनिवृत्तां प्रकृतिं पश्यति पुरुषः प्रेक्षकवद् अवस्थिता स्वच्छः। दृष्टामयो तु प्रेक्षक एको दृष्टा अहमिति प्रमत्यन्यः सति संयोगेऽपि तयोः प्रयोजनं नास्ति सर्गस्य सम्यग् ज्ञानाधिगमात् धर्मादीनां कारणप्राप्तौ तिष्ठति संस्कारवशात् चक्रभ्रमिवत् धृतशरीराः प्राप्ते शरीरे भेदे चरितार्थत्वात् प्रधान विनिवृत्तौ ऐकान्तिकम् आत्यन्तिकम् उभयं कैवल्यम् आप्नोति। पुरुषार्थ ज्ञानम् इदं गुह्यं परमर्षिणा समाख्यातम् स्थिति उत्पत्ति प्रलयाश्चित्यन्ते यत्र भूतानाम् एतत् पवित्रम् अग्र्यं मुनिरासुरै अनुकम्पया प्रददौ आसुरीरपि पंचशिखाय तेन बहुधा कृतं तन्त्रम् शिष्य परम्परयागत ईश्वरकृष्णेन च एतद् आर्याभिः संक्षिप्त आर्यमतिना सम्यग् विज्ञाय सिद्धान्तम् सप्तत्यां किल ये अर्थास्ते अर्था कृतनस्य षष्ठीतन्त्रस्य आख्यायिका विरहिता परवाद विवर्जिताश्चापि इति ईश्वर कृष्ण विरचिता सांख्यिकारिका समाप्ताः। यदि हमारी वीडियो आपको उपयोगी हो तो कृपया चैनल को सब्सक्राइब करें और शेयर करें। धन्यवाद।